तेनामृडयन्तु तेयम् युष्मागच्छनोद्वेप्तितम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृता यो रुद्रो अग्नो यो अप्सृज ओषधेषु यो रुद्रो विश्वाभुवनाभिवेश तस्मै रुद्रागनमो अस्तु तमुष्टु हियस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्यात् यक्ष्वा महेशो मनसाय रुद्रन्नमो अभ्यमसुरन्नुमस्य अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे विश्वभेषजो यगम् शिवाभिमर्शनः एते सहस्रमयुतम् पाशामृत्यो मर्त्यायहन्तवे तान् यज्ञस्य मायजा सर्वा नवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानाम् ग्रन्थिरसि रुद्रमा विश्रान्तकाः तेनान्येनाप्याघस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति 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 विष्णो सजोष सेवा वर्धन्तु भाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रजतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पाणश्च मे व्याडश्च मे शुश्च मे चित्तम् च महाधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मे ओजश्च मे सहश्च महायुश्च मे जरा च म आत्मा च मे धनुश्च मे शर्म च मे मर्म च मेऽङ्गानि च मे स्थानि च मे मनोगुंषि च मे शरीराणि च मे जैष्ठ्यम् च महाधिपत्यम् च मे मन्यश्च मे भावश्च मे मश्च मेऽम्भश्च मे जेवा च मे महिमा च मे मरिवा च मे प्रतिभा च मे भस्मा च मे द्राभुया च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वसश्च मे त्विषिश्च मे क्रीडा च मे मोजश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च मरुद्धम् च मरुद्धिश्च मे क्लुप्तम् च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मजश्च मे प्रियम् च मेणु कामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे गसश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रसोश्च मे शीरम् च मे नयश्च मे ऋतम् च मे मृतम् च मे गक्ष्मम् च मे नामयच्च मे जीवातश्च मे दीर्घायुत्वम् च मे अनमित्रम् च मे भयम् च मे सुखम् च मे सगनम् च मे सूषा च मे सुदिनम् च मे ऊर्च मे सोढृता च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सक्थिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रम् च मे औद्भिद्यम् च मे
रजश्च मे रागश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोगश्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षितिश्च मे कूयवाश्च मे अन्नञ्च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे भाषाश्च मे शिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मे नमश्च मे शाबाकाश्च मे नीलाश्च मे अश्वा च मे मृत्तिका च मे गर्गश्च मे पर्वताश्च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यञ्च मे गश्च मे शीशञ्च मे त्रवश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च महापश्च मे वेरुधश्च महोषधयश्च मे घृष्टपच्यञ्च मे घृष्टपच्यञ्च मे ग्राम्याश्च मे प्रसवारण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वित्तश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मयेवश्च मयितिश्च मे गतिश्च मे अग्निश्च मगिन्द्रश्च मे सोमश्च मगिन्द्रश्च मे सविता च मगिन्द्रश्च मे सरस्वती च मगिन्द्रश्च मे भूषा च मगिन्द्रश्च मे बृहस्पतिश्च मगिन्द्रश्च मे मित्रश्च मगिन्द्रश्च मे वरुणश्च मगिन्द्रश्च मे त्वष्टा च मगिन्द्रश्च मे धाता च मगिन्द्रश्च मे विष्णश्च मगिन्द्रश्च मे शिरो च मगिन्द्रश्च मे मरुतश्च मगिन्द्रश्च मे विश्वे च मे देवागिन्द्रश्च मे पृथिवी च मगिन्द्रश्च मे अन्तरिक्षञ्च मगिन्द्रश्च मे द्यौश्च मगिन्द्रश्च मे दिशश्च मगिन्द्रश्च मे गोर्धा च मगिन्द्रश्च मे प्रजापतिश्च मगिन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च मगुपागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च महात्रिनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्रेज महाग्रगणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदग्रहाश्च मे जग्राह्याश्च महैन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्तृतीयाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीवतश्च मे हार्योजनश्च मे यध्वश्च मे वरिगश्च मे वेदिश्च मे दृष्टिजाश्च मे श्रुतश्च मे चमसाश्च मे ग्रामाणश्च मे सरवश्च मघुवरवाश्च मे धृणवणे च मे द्रोणकलशश्च मे वायव्यानि च मे ओजभृच्च महाधमनेयश्च मे हविर्दानञ्च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे वृषदाश्च मे वृषश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्ववेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्परेरङ्कुलज्योतिषश्च मे गज्ञेन कल्पन्ताम् ऋच्य मे साम च मे स्तोमश्च मे गजश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतम् च मे होरात्रयोर्वृष्ट्या बृहद्रसन्धरे च मे गद्येन कल्पेताम् गर्भाश्च मे मत्साश्च मे त्रविश्च मे त्रवी च मे नित्यवाच्य मे नित्यौहे च मे पञ्चाविश्च मे